ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु मत्वर्थीयप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र तृतीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् तृतीये पाठे तत्र वयं सर्वादौ सूत्रं पठितवन्तः षट्कतिकतिपयचतुराणि पृथुक् इति। तस्य सूत्रस्य अस्माभिः अर्थः दृष्टः यत् षट्कतिकतिपयचतुर् इति एतेषां शब्दानां थुक् इति आगमः भवति यदा डट् परतः भवति तदा। डट् इति प्रत्ययः पूर्णार्थकः। तर्हि तत्र क्रमशः अस्माभिः रूपाणि दृष्टानि। षण्णां पूर्णः षष्ठः, कतीनां पूर्णः कथितः, तत्र कतिपयानां पूर्णः कतिपयथः, ततश्च तत्र चतुर्णां पूर्णः चतुर्थः इत्येवम् इमानि रूपाणि अस्माभिः साधितानि। तत्र उक्तं कतिपयशब्दस्य असङ्ख्यात्वे अपि अतएव ज्ञापकात् डट् प्रत्ययः भवति इति तत्र पठितं। ततः तत्र वार्तिकमेकम् अस्माभिः पठितं चतुरश्चेतावाद्यक्षरलोपश्च इति। तत्र चतुरशब्दात् पूर्णार्थकः च प्रत्ययः अपि भवति, यत् इति प्रत्ययोऽपि भवति। अपि चतुर् इति शब्दे यः आद्यः च इति वर्तते, अकारसहितः च इति, तस्यापि लोपः भवति। च प्रत्यये परतः तुरीयः, यत् प्रत्यये परतः तुर्यः इति रूपद्वयं सिद्धं भवति इति अस्माभिः तत्र पठितं। तदनन्तरं बहुपूगगणसङ्घस्य तिथुक् इति सूत्रम् अस्माभिः पठितं। तत्र डटि परतः तिथुक् आगमः बहुपूगगणसङ्घस्य, बहुपूगगणसङ्घ इत्येतेषां शब्दानां सः आगमः भवति इत्यर्थः। ततः तत्र सिद्धान्तः अपि अयं पठितः यत् पूगसङ्घयोः असङ्ख्यात्वे अपि अतएव ज्ञापकात् डट् भवति इति। तत्र बहुतिथः, पूगतिथः, गणतिथः, सङ्घतिथः इत्यादीनि उदाहरणानि क्रमशः अस्माभिः साधितानि। ततः अग्रे सूत्रम् अस्माभिः तत्र वतोरिथुक् इति पठितं। वत्वन्तात् शब्दात् यदा डट् परतः भवति तदा तस्य वत्वन्तस्य शब्दस्य तत्र इथुक् आगमः भवति। यावतिथः, तावतिथः, एतावतिथः इत्यादीनि रूपाणि अस्माभिः तत्र दृष्टानि, चिन्तितानि। तदनन्तरं द्वेस्तीयः इति सूत्रं पठितं। द्विशब्दात् पूर्णार्थकः तीय इति प्रत्ययः भवति, डटः अपवादः। द्वयोः पूर्णः द्वितीयः इति रूपं तत्र साधितं। तदनन्तरम् अग्रिमं सूत्रं त्रयः सम्प्रसारणं च इति पठितं। तत्र तृतीयः इति रूपम् अस्माभिः साधितं। तत्र त्रि इत्यस्मात् शब्दात् तीयप्रत्ययः सम्प्रसारणं च तत्र कृतम् अस्माभिः सम्प्रसारणादिना। तृतीयः इति प्रयोगः तत्र साधितः। तदनन्तरं सूत्रं तत्र अस्माभिः पठितं विंशत्यादिभ्यस्तमडन्यतरस्य। विंशत्यादयः ये सन्ति तेभ्यः डटः तमडागमः भवति विकल्पेन इति अस्माभिः पठितं। तत्र विंशतितमः विंशः नाम तमडागमपक्षे विंशतितमः इति प्रयोगः साधितः। अपि च डटः पक्षे
विंशः इति प्रयोगः च तत्र साधितः। एवञ्च एकविंशतितमः एकविंशः इति अन्यदपि रूपद्वयं तत्र अस्माभिः साधितं। तदनन्तरं नित्यं शतादिमासार्धमाससंवत्सराच्च इति अग्रिमं सूत्रम् अस्माभिः पठितं। तत्र शतादिभ्यः मासात् अर्धमासात् संवत्सराच्च परस्य डटः नित्यं तमडागमः स्यात् इति अर्थः तत्र दृष्टः। तदनन्तरं तत्र शतस्य पूर्णः शततमः एकशततमः इति उदाहरणद्वयं पठितं। मासादिभ्यः शब्देभ्यः एतस्मात् ज्ञापकादेव डट् प्रत्ययः भवति इत्यपि तत्र उक्तं मूले। ततः मासतमः अर्धमासतमः संवत्सरतमः इत्यादीनि अपि रूपाणि तत्र अस्माभिः साधितानि। ततः तत्र अस्माभिः अग्रिमं सूत्रं पठितं पठ्यमानं च वर्तते। षष्ट्यादेश्च सङ्ख्यादेः। तस्य सूत्रस्य अर्थः अपि दृष्टः। तत्र गतपाठस्य अन्तिमा पङ्क्तिः अपि अस्य सूत्रस्य अर्थत्वेन एव अस्माभिः पठिता। षष्ट्यादेश्च सङ्ख्यादेः ततः उक्तवान् व्याख्याता असङ्ख्यापूर्वपदात् षष्ट्यादेः परस्य डटः नित्यं तमडागमः स्यात् इत्यर्थः। न डटः तमट् इति आगमः भवति इति। तदनन्तरं तत्र केवलः सूत्रार्थः एव गतपाठे पठितः अस्य सूत्रस्य। उदाहरणानि तु द्रष्टव्यानि वर्तन्ते। अयम् अस्य मत्वर्थीयप्रकरणस्य तृतीयः पाठः सम्पन्नः। अधुना तावत् अस्य प्रकरणस्य तद्धितेषु मत्वर्थीयप्रकरणस्य अस्माकं क्रमे तत्र चतुर्थः पाठः आरब्धः भवति। तत्र अग्रे कथयति व्याख्याता विंशत्यादिभ्यः इति विकल्पस्य अपवादः। विंशत्यादिभ्यस्तमडन्यतरस्याम् इत्यनेन विकल्पेन खलु तमडुच्यते। तस्यायमपवादः भवति। एतेन किमुच्यते? असङ्ख्यापूर्वपदात् षष्ट्यादेः परतः यः डट् तस्य नित्यतया तमडागमः भवति इति। समीचीनं। ततः तत्र एकषष्टः एकषष्टितमः इति उदाहरणद्वयं मूले प्रदत्तं वर्तते। समीचीनं। तर्हि तत्र इतः पूर्वं व्याख्यात्रा उक्तं खलु विंशत्यादिभ्यः इति विकल्पस्य अपवादः। सत्यं। वस्तुतः तेन अपवादः कस्मिन् अंशे इति अत्र अवगन्तव्यमस्ति। तत्र असङ्ख्यादिः यदि षष्ट्यादिः वर्तते तत्र तमट् न भवत्येव। सत्यं। तत्र तमट् नित्यतया भवति इति न भवति इति न नित्यतया भवति, विकल्पः नास्ति। परन्तु षष्ट्यादिः यः सङ्ख्यादिः वर्तते तत्र तु तमड् विकल्पेन भवत्येव। समीचीनम्। अतः षष्टि इति यः असङ्ख्यादिः शब्दः वर्तते तस्मात् तत्र केवलः तमडेव, पक्षे डट् न भवति। अर्थः षष्टितमः इति एकः एव प्रयोगः तत्र भवति। समीचीनं। तत्र
षष्ठः इति वक्तुं न शक्नुमः। डटपक्षीयं डट पक्षरूपं तस्य न भवत्येव। यतः पूर्वं 20, 30, 40, 50 इति इमानि रूपाणि यथा साधितानि तथा अत्र न भवत्येव। अत्र तु केवलं षष्टितमः तमड एव भवति इति। यतः संख्या अस्य आदौ नास्ति, षष्ट्यादिषु च अयम् अन्तर्भवति। एवमेव 70 यत्रापि 70तमः तावदेव, 80तमः तावदेव, 90तमः तावदेव। समीचीनम्। तत्र गतप्रकरणेषु यत्र यत्र षष्टेः अपि ऊर्ध्वं संख्या गच्छति स्म तदा अहं द्विधा संख्याः वदामि स्म, भवन्तः स्मरेयुः कदाचित्। अतः सा द्विधा संख्या या उच्यते स्म तस्याः तत्र मया इदमपि उच्यते स्म, कथमत्र द्विविधा नाम एकषष्टः इत्यपि भवति, एकषष्टितमः इत्यपि भवति, परन्तु षष्टितमः इत्येव भवति, षष्ठः इति न भवति इति तद्धितप्रकरणे वयं पठिष्यामः। अतः सोऽयं कालः अस्माकं पुरतः अस्ति अधुना उपस्थितः इति वयं तां व्यवस्थाम् अस्मिन् प्रकरणे अत्र पठन्तः स्मः। समीचीनम्। ततः मूले एकषष्टः एकषष्टितमः इति उदाहरणं प्रदत्तं, परन्तु ततः पूर्वं मूले अन्यदपि कथयति। व्याख्यात्रा तु एकषष्टः इति अनयोः विषये चर्चा कृता, परन्तु उदाहरणं यद् मया अधुनैव साधितं षष्टितमः। अस्मात् तु केवलः तमड एव, न तु विकल्पेन तमट इति। अग्रे कथयति मूले पश्यन्तु। संख्यादेस्तु नाम षष्ट्यादिः यः संख्यादिः वर्तते, विंशत्यादिभ्यः इति विकल्प एव। तत्र तु विंशत्यादिभ्यस्तमडन्यकरस्याम् इत्यनेन सूत्रेण विकल्पेन तमट् इति प्रत्ययः भवत्येव इति भावः। समीचीनम्। ततः तत्र तमटः पक्षे एकषष्टितमः इति प्रयोगः। तमट् यत्र न भवति, केवलः डटेव भवति, तत्र एकषष्टः। एकषष्टेः पूरणः एवं खलु। एवं रीत्या अत्र विग्रहः कर्तव्यः। वनव एकषष्टेः पूर्णः, एवमेव विग्रहः किल कर्तव्यः। षष्टितमः इत्यत्र तु षष्टेः पूर्णः, परन्तु अत्र एकषष्टेः पूर्णः इत्यस्मिन् अर्थे तत्र डट् प्रत्ययः। डटः पक्षे एकषष्टि डट्, एकषष्टि टेः इत्यनेन टिलोपः। एकषष्टि इत्यत्र यः इकारः अस्ति तस्य लोपः भवति। एकषष्टा सुप्रत्ययः सस्य ऋत्वविसर्गे सति एकषष्टः इति प्रयोगः सिद्धः भवति। तमडपि भवति। अतः तमटः पक्षे एकषष्टितमः इति प्रयोगः एव तत्र अस्माभिः ज्ञेयः। समीचीनम्। अग्रे कथयति। संख्यादित्वात् नित्यस्य तमटः अभावे विंशत्यादिभ्यः इति डटः तमड्विकल्पः इति। तदेव एषः विषयः ज्ञातः एव, अधुना व्याख्यात एव अयं विषयः। नाम तमटः विकल्पः भवति संख्यादित्वात्, नाम नित्यतया तमट् न भवति इति भावः, विकल्पेन एव भवति इति। अग्रे कथयति। तमडभावे डटि यस्येति इति इकारलोपे एकषष्ट इति रूपम्। यस्येति इति कथयन् अस्ति वस्तुतः। टेः इत्यनेन वक्तव्यं, यतः डित् प्रत्ययः परतः वर्तते, तेन टेः एव लोपः तत्र वक्तव्यः। परन्तु यस्येति च इत्यस्यापि प्रवृत्तिः वर्तते, परन्तु डित् परकत्वं वर्तते कृत्वा टेः इत्यनेन अत्र लोपकथनं न्याय्यं, यथा पूर्वमपि अस्माभिः सर्वत्र ज्ञातमेव कृतञ्च।
इति मम भाति विशेषस्तु द्रष्टव्यः भवन्तः चिन्तयिष्यन्ति श्रोतारः समीचीनम् इति यद्यपि सूत्रे सर्वोपि विचारः समाप्तः परन्तु व्याख्यातरा कश्चन विशेषः तत्र अग्रे अस्ति उच्यमानः तत्र वस्तुतः पुस्तके तु एकमेव उदाहरणमस्ति अन्यानि उदाहरणानि अस्माभिः स्वयं ज्ञातव्यानि द्विषष्टितमः त्रिषष्टः त्रिषष्टितमः चतुष्षष्टः चतुष्षष्टितमः इत्येवं रीत्या अग्रेपि सप्ततितमः एकसप्ततः एकसप्ततितमः द्वासप्ततः द्वासप्ततितमः एवमेव अशीतितमः एकाशीतः एकाशीतितमः द्व्यशीतः द्व्यशीतितमः एवमेव नवति इत्यत्रापि एकनवतितमः एकनवतः एवं रीत्या विकल्पेन अग्रे अग्रे सर्वत्रापि रूपाणि तत्र अस्माभिः ज्ञेयानि समीचीनं ततः कथयति ननु केवलात् षष्ट्यादेः विहितस्य नित्यतमटः संख्यादेः कथं प्रसक्तिः एवं खलु केवलात् षष्ट्यादेः विहितस्य नित्यतमटः नाम षष्ट्यादेश्च संख्यादेः तत्र षष्ट्यादेः विहितः यः तमट् सः संख्यादेः कथं प्रवृत्तिम् अर्हति कुतः कथयति तमडागमविधेः अप्रत्ययविधित्वे अपि तमडविधिः आगमविधिः कश्चन वर्तते अतः अप्रत्ययविधित्वे अपि नाम प्रत्ययविधित्वं तस्य नास्ति तमटिति प्रत्ययविधित्वं न भजते अप्रत्ययविधित्वमेव भजते इति एवं खलु कथयति ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इति निषेधात् एवं खलु नाम षष्ट्यादीनां तु तमड् अङ्गीक्रियते परन्तु संख्यादिः यः षष्ट्यादिः तस्मात् तमट् कथं यतोहि प्रत्ययविधौ तदन्तविधेः प्रतिषेधः उच्यते नाम ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति नाम तदेव प्रत्ययविधौ तदन्तविधेः प्रतिषेधः उच्यते तस्यैव वार्तिकस्य इं परिभाषा अनुवादरूपा भवति का ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इति तर्हि इति चेत् नाम इत्येवं रीत्या यदि भवता अत्र आक्षिप्यते इति चेत् मैवं तथा न वक्तव्यं कुतः कथयति असङ्ख्यादेः इति हि इह प्रकरणे ग्रहणवता प्रातिपदिकेन तदन्तविधिं ज्ञापयति असङ्ख्यादेः इति यत्पदम् अत्र प्रयुक्तं वर्तते तत्पदं निषेधः यः उक्तः वर्तते षष्ट्यादेः असङ्ख्यादेः सः निषेधः एव ज्ञापकः भवति यत् असङ्ख्यादिः यः षष्ट्यादिः वर्तते तस्मात् नित्यं तमट् यस्तु संख्यादिः षष्ट्यादिः वर्तते तस्मात् तु विकल्पेन तमट् इति अतः इदं पदमेव अत्र तदन्तविधेः ज्ञापकं भवति इति भावः कथयति तेन विंशत्यादिभ्यः तमडन्यतरस्यामिति पूर्वसूत्रम् एकविंशतितमः इत्यादावपि प्रवर्तते इति भाष्ये स्पष्टम् तत्र गतसूत्रे उक्तवान् आसीत् खलु नाम एकविंशतितमः इत्यत्र तु तदन्तविधिना तमट् भवत्येव इति अग्रे वक्ष्यते तद् अग्रे क्व नाम अत्रैव अधुनैव उच्यमानं वर्तते इति भावः इत्यादावपि प्रवर्तते भाष्ये स्पष्टं नाम एवं रीत्या भाष्ये स्पष्टतया उक्तं वर्तते इति भावः समीचीनम् अग्रे कथयति एवञ्च एकान्नविंशतितमः इत्यपि सिद्धम् एकान्नविंशतितमः इति प्रयोगः अपि अत्र सिद्धो भवति इति भावः समीचीनम् इति कश्चन विशेषः अत्र उक्तः
भाष्यगतसिद्धान्तः एव वस्तुतः व्याख्यात्रा सरलीकृत्य उक्तः। समीचीनं। ततः तत्र अस्मिन् सूत्रे तु एतावानेव विशेषः भवति। अधुना वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं च तत्र सूत्रं भवति मतौ छः सूक्तसाम्नोः इति। सूत्रे अस्मिन् त्रीणि पदानि भवन्ति। मतौ इति एकं, छः इति अपरं, सूक्तसाम्नोः इति च तृतीयं पदं भवति। तत्र मतौ इति सप्तम्यन्तं पदं भवति। सप्तमी विभक्तेः एकवचनान्तं पदं भवति। छः इति प्रथमान्तं भवति। प्रथमाविभक्तेः एकवचनान्तं भवति। सूक्तसाम्नोः, सूक्तसाम्नोः इति सप्तम्यन्तं पदं भवति। सप्तमी विभक्तेः एकवचनान्तं नैव द्विवचनान्तं पदं भवति। तत्र विग्रहः ज्ञातव्यः। सूक्तं च साम च सूक्तसामनी इतरेतरयोगद्वन्द्वसमासः भवति। तयोः सूक्तसाम्नोः इति उक्तमेव। सप्तमी विभक्तेः द्विवचनान्तम् इदं पदं भवति इति। ततः प्रकृतसूत्रं प्रति किं किम् अनुवर्तते इति पश्यामः। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति एतावत् इति एतावान् अधिकारसमुदायः अत्र अनुवर्तते। समीचीनं। तत्र व्याख्याता कथयति मतुशब्दः मत्वर्थे लाक्षणिकः इत्याह। अत्र मतौ इति सप्तम्यन्तं यत् प्रयुक्तं किल, वस्तुतः तत्र मूलशब्दः कः इति चेत् मतु इति उकारान्तः मूलशब्दः तत्र भवति। मतु इति तस्य सप्तमी विभक्तेः एकवचनान्तम् इदं रूपं भवति मतौ इति। समीचीनं। तत्र अतः एव नाम मतुशब्दः मत्वर्थे नाम मतुप्रत्ययस्य अर्थे अत्र लाक्षणिकः लक्षणया व्यवह्रियते। मतुपश्च अर्थः कः अचिरेण अग्रे पठिष्यते। तदस्यास्त्यस्मिन् इति मतुप्। तत् अस्य अस्ति अथवा तत् अस्मिन् अस्ति इत्यस्मिन् अर्थे तत्र मतुप् इति प्रत्ययो भवति। तदा अग्रे पठिष्यते। समीचीनं। तर्हि तत्र अतएव मूले उक्तं किं मत्वर्थे च स्यात् इति। सूक्तसाम्नोः समग्रतया नाम शेषपूर्णेन सूत्रार्थः उक्तः वर्तते। वस्तुतः सूत्रार्थः अस्माभिः पूर्णतया ज्ञेयः। तत्र मत्वर्थे च प्रत्ययः भवति यदि सूक्तम् अथवा साम अर्थात् साममन्त्रस्य गानविशेषः यदि तत्र गम्यमानः भवति, नाम एतदर्थद्वयं यदि गम्यमानं भवति तर्हि तत्र उदाह्रियते। मूले पश्यन्तु, व्याख्याता तत्र इङ्गितं करोति अच्छावाकीयं सूक्तम् इति। मूले पश्यन्तु, अच्छावाकशब्दः अस्मिन् अस्ति, मतु अर्थः खलु, तत् अस्मिन् अस्ति, अतः एतादृशः अर्थः विग्रहे स्वीकृतः। अतएव वस्तुतः अत्र सूत्रार्थकरणवेलायाम् अवधानं कर्तव्यं यत् प्रथमान्तात् अत्र मत्वर्थे च प्रत्ययः भविष्यति। प्रथमान्तात् भविष्यति च अर्थः कुतः लब्धः? मतुबर्थात् लब्धः। मतुबर्थः कुतः प्राप्तः? मतुपः अर्थः कुतः लब्धः इति चेत् सूत्रे विद्यमानात्
मतौ इति सप्तम्यन्तात् मतुवर्थः लब्धः। अतः तस्य इदं सप्तम्यन्तं भवति। समीचीनम्। अतः तत्र अग्रे उक्तं उदाहरणं साधनीयं वर्तते। मूले पश्यन्तु, अच्छावाकशब्दः अस्मिन् अस्ति, अच्छावाकीयं सूक्तम्। व्याख्याता कथयति, अच्छावाकशब्दः अस्य अस्ति अस्मिन् अस्ति इति वा विग्रहः, कुतः तदस्यास्तस्मिन् इति मतुः इति। तर्हि अच्छावाक् इत्यस्मात् शब्दात् छप् प्रत्ययः भवति, अच्छावाक सु इति प्रथमान्तात् छप् प्रत्ययः, अच्छावाकच्छासु इत्यस्य लोपः भवति, अच्छावाकच्छा छ स्थानस्य ईय इति आदेशः भवति, अच्छावाक ईय, यस्येति चैत्यनेन अकारलोपः भवति, अच्छावाक् ईय, अच्छावाकीय। तत्र मम ग्रन्थे अनुस्वारस्य अभावः दृश्यते, अतः यदि भवतामपि दोषः अस्ति तं दोषं सम्यक् कुर्वन्तु। अच्छावाकीयम् इति तत्र अनुस्वारापेक्षा वर्तते। अच्छावाकीयं सूक्तम्, अच्छावाकीयं सूक्तं। समीचीनम्। तत्र व्याख्याता कथयति, इदं तु प्रथमम् उदाहरणं। तर्हि अच्छावाकीयम् इत्यस्य अर्थः कः ज्ञातः अस्माभिः आहत्य। अच्छावाकशब्दः अस्मिन् अस्ति अथवा अस्य अस्ति इति अर्थः तत्र अस्माभिः ज्ञातः। समीचीनं। ततः तत्र अग्रिमम् उदाहरणं पश्यामः। अग्रे उदाहरणं वर्तते, पश्यन्तु। वारतन्तीयं सामेति, मूले पश्यन्तु, वारवन्तीयं, वारतन्तीयम् इति न मया सङ्गतं पठितं, पुनः शुद्धं पठामि। वारवन्तीयं साम। व्याख्याता कथयति, अश्वं नत्वा वारवन्तम् इत्यस्यां ऋचि अध्यूढम् इत्यर्थः। एवम् अस्य वामीयम् इत्यपि, नाम अस्य वामीयम् इत्यादीनि अपि रूपाणि सिद्ध्यन्ति इति भावः। अस्य वामीयम् इति भाष्ये उदाह्रियते, अत्र तु न दत्तं वर्तते। अत्र वारतन्तीयम् इत्येव उदाहरणं दृश्यते। नाम यस्मिन् सामगाने वारतन्त इति शब्दः वर्तते, तादृशं सामगानम् अथवा तादृशं साम वारतन्तीयं साम भवति। तर्हि अत्रापि वारवन्त, अहं पुनः पुनः वारतन्त इति वदन् अस्मि, वारवन्त इति इत्येव शुद्धं। वारवन्त इत्याख्यः शब्दः यस्मिन् सामगाने आयाति, तादृशं तत् सामगानम् अथवा तादृशं तत् साम वारवन्तीयम् इति भवति। अतः तत्र वारवन्त इत्यस्मात् शब्दात् छप् प्रत्ययः, तस्य ईयादेशः, वारवन्त इत्यत्र विद्यमानः यः अकारः तस्य लोपः भवति, वारवन्त् ईय, वारवन्तीय। सु अं पूर्वरूपं च तत्र कुर्मः, वारवन्तीयम् इति तत्र सिद्धं भवति। समीचीनम्। ततः अग्रे, नाम तस्य अर्थः उक्तः व्याख्यात्र, न अश्वं नत्वा वारवन्तम् इत्यस्यां ऋचि अध्यूढम् इति, नाम तस्यां ऋचि अध्यूढं तत्र दृश्यते, पठ्यते अथवा श्रूयते। अतः इदं साम वारवन्तीयं साम भवति इति भावः। एवम् अस्य वामीयम् इति अन्यदुदाहरणं वर्तते, मतौ छत्सूक्तसामनः इत्यत्र भाष्ये इदम् उदाहरणं दृश्यते। मूले नोक्तं, परन्तु व्याख्यात्र उच्यमानं वर्तते। तत्र
कथयति अस्य वामस्य इत्यस्य एकदेशानुकरणम् अस्य वाम इति। तस्मात् छः नाम तत्र यद्यपि अस्य इति षष्ठ्यन्तं वर्तते परन्तु तत्र अनुकरणसन्दर्भे षष्ठ्याः लुक् न भवति, षष्ठी तथैव तत्र स्वीकृता वर्तते अस्य वाम। अतः अस्य वाम इत्यस्मात् छ प्रत्ययः भवति। अस्य वामन् छ इ आदेशः टेः लोपः। कः अर्थः नाम टेः लोपानन्तरं किम् अवशिष्यते अस्य वाम ईय अस्य वामीय सुप्रत्ययः सस्य ऋत्वविसर्गे सति अस्य वामीयम् इति रूपं सिद्धं भवति। अस्य वामीयं साम इति। अग्रे व्याख्याता कथयति अस्य वामशब्दसंयुक्तम् इत्यर्थः। नाम इदं साम अस्य वामशब्दसंयुक्तं वर्तते अथवा इदं सामगान अस्य वामशब्दयुक्तं वर्तते इति भावः इति अर्थः। अग्रे कथयति प्रकृतिवदनुकरणम् इत्यस्य अनित्यत्वात् सुपो लुकु। एवं खलु प्रकृतिवद अनुकरणम् इत्यस्य अनित्यत्वात् नाम तद् अनित्यत्वं तस्य वर्तते सुपो लुक्। कस्य सुपः लुकः विषये उच्यते अस्य वामीयम् इति खलु साधितं। प्रकृतिवद अनुकरणं भवति इति खलु उच्यते। प्रकृति अस्य वाम इति प्रकृतिः अस्य वाम इति अपि यदि गृहीता तर्हि तत्र अस्य इत्यत्र यः सुप् वर्तते तस्य तु लुक् नास्ति वा न वा। परन्तु वामशब्दात् विहितः यः सुप् तस्य लुकः विषये व्याख्याता कथयन् स्यात् इति अहं चिन्तयामि। अन्यथा अस्य इति यदि तत्र षष्ठ्यन्तं वर्तते तर्हि तु तस्य तु तत्र विद्यमानायाः षष्ठ्याः तु लुक् न जातः वर्तते खलु। वामशब्दोत्तरतः वर्तते या विभक्तिः यः सुप् तस्य लुक् विषयः अत्र व्याख्यात्रा उच्यमानः वर्तते वा इति अत्र किञ्चित् अनुसन्धेयं भवतु। यद्यपि मूले इदमुदाहरणं न चर्चितं परन्तु भाष्ये वर्तते इदमुदाहरणम्। अतः अधिकविस्तारार्थं तु अस्माभिः अत्र भाष्यमपि शक्यं द्रष्टुं। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अधुना वयम् अग्रिमं सूत्रं तत्र पठामः। अग्रे सूत्रं भवति अध्यायानुवाकयोर्लुकु इति। तत्र अस्मिन् सूत्रे द्वे पदे स्तः। अध्यायानुवाकयोः इति एकं पदं भवति। तदिदं पदं तत्र सप्तमी विभक्तेः द्विवचनान्तं पदं भवति। लुक् इति तु तत्र प्रथमान्तं पदं भवति। प्रथमाविभक्तेः एकवचनान्तं पदं भवति लुक् इति। समीचीनं। तत्र अध्यायश्च अनुवाकश्च अध्यायानुवाकौ तयोः अध्यायानुवाकयोः एवं रीत्या इतरेतरयोगद्वन्द्वः अवगन्तव्यः। समीचीनं। मतौछः सूक्तसाम्नः इत्यस्मात् सूत्रात् मतौछः इत्यनुवर्तते। मतौ इति छः इति च तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्येते च अधिकाराः अत्र अनुवर्तन्ते। ततः अत्र अग्रे उच्यते नाम अत्र सूत्रार्थः अस्माभिः द्रष्टव्यः वर्तते। मूले तु शेषपूर्णेन सूत्रार्थः उक्तः वर्तते। मत्वर्थस्य छस्य अर्थात् लुक् भवति इति भावः। तर्हि समग्रतया सूत्रार्थः अत्र कथं ज्ञातव्यः इति चेत् प्रथमान्तात् मत्वर्थस्य
छप् प्रत्ययस्य लुक् भवति। अध्यायानुवाकार्थः अर्थात् अध्यायार्थः अथवा अनुवाकार्थः वा यदि तत्र गम्यमानः भवति तर्हि समीचीनम्। ततः अग्रे व्याख्याता किं कथयन्नस्ति तत् पश्यामः। ननु अध्यायानुवाकयोः अभिधेयत्वे छस्य कथं प्राप्तिः? नाम छस्य प्राप्तिः कथं भवेत् इति। कुतः कथयति? सूक्तसाम्नोः एव नियमितत्वात्। यतः छप् प्रत्ययस्तु गतसूत्रे सूक्तसाम्नोः अर्थे गम्यमाने एव विहितः वर्तते, न तु अध्यायार्थे न च अनुवाकार्थे। एवं खलु? कथयति इति नियमात् इत्यतः आह अत एवेति। मूले पश्यन्तु, अतएव ज्ञापकात् छः। नाम गतसूत्रेण अत्र छप् प्रत्ययः नैव प्राप्तः, परन्तु एतेन ज्ञापकबलेन एव तत्र छप् प्रत्ययः अस्माभिः अवगन्तव्यः इति भावः। समीचीनम्। अतः तत्र छप् प्रत्ययः ज्ञापकबलादेव अत्र साधनीयः। समीचीनं। कथयति अग्रे विधानसामर्थ्यान्न विकल्पेन लुकु इति। तत्र कथयति मतुप्रकरणे एव अस्मिन् सूत्रे कर्तव्ये, नाम मतुवर्थः अत्र वर्तते, अतः इदं सूत्रं मतुप्रकरणे एव पठनीयम् आसीत् खलु। अर्थात् तदस्यास्त्यस्मिन् इति मतुपितिः अत्र मत्वर्तिः प्रकरणे एव अग्रे यत्र सूत्रं पठितं तत्रैव अथवा ततः परमेव अस्य सूत्रस्यापि पठनं युज्यते स्म खलु। अत्रैव आगत्य इहैव आगत्य अस्य पठनं कुतः? कथयति मतुप्रकरणे एव अस्मिन् सूत्रे कर्तव्ये, अत्र प्रकरणे छस्य लुग्विधानसामर्थ्यात् इति कैयटः कथयति किं विधानसामर्थ्यान् न विकल्पेन लुक्, नाम विकल्पेन लुक् अत्र न भवति। छप् प्रत्ययस्य, परन्तु नैव नास्ति विधानसामर्थ्यात् च विकल्पेन लुक् इति। विधानसामर्थ्यात् विकल्पेन लुक् इति उच्यमानं वर्तते। पुनः कैयटं पश्यन्तु, मतुप्रकरणे एव अस्मिन् सूत्रे कर्तव्ये, अत्र प्रकरणे छस्य लुग्विधानसामर्थ्यात्, अत्र प्रकरणे लुग्विधानसामर्थ्यात् तत्र विकल्पेन लुग् वक्तव्यः इति कैयटेन उक्तं वर्तते। कथयति भाष्ये तु अध्यायानुवाकयोर्वा लुग् वक्तव्यः इति वचनमेव आरब्धं, तत्र तु वचनमेव साक्षात् आरब्धं वर्तते। पश्यन्तु कुतः इति चेत् सूत्रकारेणापि स्वयं तत्र पश्यन्तु तदस्यास्त्यस्मिन् इति मतुः पञ्चमाध्यायस्य द्वितीयपादस्य 94तमं सूत्रं वर्तते। अध्यायानुवाकयोर्लुग् इति सूत्रं कुत्र वर्तते? 6तमं सूत्रं वर्तते। एवं खलु? तर्हि मतुवर्थम् उक्त्वा ततः परम् इदं सूत्रं खलु वक्तव्यमासीत्। अत्र कुतः उच्यमानं वर्तते इति चेत् तत्र मतुप्रकरणे इदं सूत्रम् अनुक्त्वा प्रकृते इदं सूत्रम् उच्यमानं वर्तते। तेन ज्ञायते किं ज्ञायते इति चेत् यत् प्रकृते अयं लुक् विकल्पेन भवति, नित्यतया न भवति इति भावः। तत्र मूले विधानसामर्थ्याच्च इति अस्ति, न इति नास्ति, च इति। मया एव तदा दुष्टं दृष्ट्वा दुष्टम् उक्तं। समीचीनं। तेन रूपद्वयं भवति, गर्दभाण्डः गर्दभाण्डीयः इति। तत्र कथमत्र विग्रहः इति चेत् तत्र यस्मिन् अध्याये यस्मिन् अनुवाके गर्दभाण्ड इति शब्दः वर्तते, गर्दभस्य अण्ड इति किमपि तत्र अर्थः विवक्षितः स्यात्, गर्दभाण्ड इति शब्दः प्रयुक्तः भवति, सः अध्यायः
गर्दभाण्डः भवति अथवा गर्दभाण्डीयः भवति इति भावः। तर्हि गर्दभाण्ड् इति प्रथमान्तः तत्र छप् प्रत्ययः भवति ज्ञापकबलात्, तस्य च लुक् भवति। वा न वा? तस्य लुक् भवति। अतः तत्र पक्षे लुक् न भवति। यतः भाष्ये अपि च कैयटानुसारम् आदौ भाष्यस्य वचनं भवति, कैयटसिद्धान्तस्तु अनन्तरं भाष्यवचनानुरोधेन अत्र विकल्पः वर्तते। अतः पक्षे छप् प्रत्ययः भवत्येव, तस्य लुग् न भवति इति भावः। अतः तस्य ईयादेशे सति गर्दभाण्डीय इति प्रयोगः तत्र सिद्धः भवति। समीचीनम्। अग्रे उक्तं गर्दभाण्डशब्दसंयुक्तः अध्यायः अनुवाकः वा इत्यर्थः। अयमर्थः पूर्वमुक्तः एव। व्याख्याता कथयति भाष्योदाहरणादेव क्वचित् एतन्नामकः अध्यायः अनुवाकः वा अन्वेष्यः। नाम भाष्ये उक्तं वर्तते, परन्तु अयम् अध्यायः अयम् अनुवाकः वा क्व स्यात् इति तस्य अन्वेषणं नितान्तं कर्तव्यमेव इति कथयति। समीचीनं। तर्हि तत्र एतावान् विशेषः अस्मिन् सूत्रे तत्र भवति। समीचीनम्। इदानीं तत्र वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं वर्तते विमुक्तादिभ्योऽण् इत्यस्ति। तस्मिन् सूत्रे प्रथमं पदं भवति विमुक्तादिभ्यः, द्वितीयं च पदं भवति अण् इति। तत्र विमुक्तादिभ्यः इति पञ्चम्यन्तं भवति। तत्र विमुक्तः आदौ येषां ते विमुक्तादयः, तेभ्यः विमुक्तादिभ्यः इति। अण् इति तु विधीयमानं प्रथमान्तं भवति। ततः तत्र प्रकृते किं किम् अनुवर्तते इति द्रष्टव्यम्। अध्यायानुवाकयोर्लुक् इत्यस्मात् सूत्रात् अध्यायानुवाकयोः इत्यनुवर्तते। मतौ छत्सूक्तसाम्नोः इत्यस्मात् सूत्रात् मतौ इत्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्येते च अधिकाराः तत्र अनुवर्तन्ते। समीचीनं। कः सूत्रस्य अर्थः? मूले कथयति मत्वर्थे अध्यायानुवाकयोः, अर्थात् मत्वर्थे अध्यायानुवाकयोः अर्थयोः गम्यमानयोः नैव एतत् अग्रे उक्तं। ततः पूर्वं मया एतत् गोषदादिभ्योऽण् इत्यस्य सूत्रार्थः पठितः। पूर्वं गच्छामः। विमुक्तादिभ्योऽण् इत्यत्र कथयति मूले पश्यन्तु। मत्वर्थे अण् स्यात् अध्यायानुवाकयोः, नाम विमुक्तादिगणपठितेभ्यः शब्देभ्यः मत्वर्थे अण् प्रत्ययः भवति इति भावः। ततः तत्र उदाहरणस्य रूपसिद्धेः पूर्वम् अस्माभिः विमुक्तादिगणे के शब्दाः सन्ति तत्र पठिताः इति द्रष्टव्यं वर्तते। गणपाठे तत्र शब्दाः सन्ति एवं विमुक्त, देवासुर, रक्षोसुर, उपसद, सुवर्ण, परिसारक, सदसत्, वसु, मरुत्, पत्नीवत्, वसुमत्, महीयत्व, सत्वत, बर्हवत्, दशार्ण, दशार्ह, वयस्, हविर्धान, पतत्रिन्, महित्री, अस्य हत्य, सोमापूषन्, इडा, अग्रा विष्णु, उर्वशी, वृत्रहन्। एतावन्तः शब्दाः तत्र पठिताः वर्तन्ते। विमुक्तशब्दः प्रथमः एव भवति। अतः वैमुक्ति इति उदाहर्यते। मूले पश्यन्तु
विमुक्तशब्दः अस्मिन् अस्ति इति वैमुक्तः। अस्मिन् नाम कस्मिन्? अस्मिन् अध्याये अथवा अस्मिन् अनुवाके अस्ति इति कृत्वा अयम् अनुवाकः वैमुक्तः अथवा अयम् अध्यायः वैमुक्तः भवति इति भावः। तदेव व्याख्याता कथयन् अस्ति विमुक्तशब्दयुक्तः अध्यायः अनुवाकः वा इत्यर्थः। समीचीनम्। अग्रे दैवासुरः इति उक्तं वर्तते। यथा द्वितीयः एव शब्दः गणे दृश्यते, देवासुरः। तर्हि देवासुरः इति शब्दः अस्मिन् अस्ति इति, देवासुर इति शब्दः अस्मिन् अस्ति इति दैवासुरः अध्यायः अथवा दैवासुरः अनुवाकः इति अर्थः तत्र अवगतः भवति। सम्यक्। एतावानेव विशेषः अस्मिन् सूत्रे च तत्र भवति। अग्रिमं सूत्रं तत्र भवति गोषदादिभ्यो वुन् इति। तत्र सूत्रे द्वे पदे स्तः। गोषदादिभ्यः इत्येकं, वुन् इति च अपरम्। तत्र गोषद आदिः येषां ते गोषदादयः, तेभ्यः गोषदादिभ्यः अयमपि कश्चन गणः। बहुव्रीहिसमासः भवति अस्मिन् पदे, वुन् इति द्वितीयं पदं भवति प्रथमान्तम्। अध्यायानुवाकयोर्लुक् इत्यस्मात् अध्यायानुवाकयोः इति अनुवर्तते। मतौ च सूक्तसामनोः इत्यस्मात् सूत्रात् मतौ इति अनुवर्तते। ततः तद्धिताः ज्ञाप्रातिपदिकः प्रत्ययः परश्च इत्येते च अधिकाराः अत्र अनुवर्तन्ते। समीचीनं। गोषद नाम सूत्रस्य अर्थः कः? तत्र मूले कथयति मत्वर्थे अध्यायानुवाकयोः, नाम गोषदादिगणे पठितेभ्यः शब्देभ्यः मत्वर्थे अध्यायानुवाकयोः अर्थयोः गम्यमानयोः अथवा अध्यायानुवाकयोः वाच्ययोः अत्र वुन् प्रत्ययः भवति इति भावः। व्याख्यातः कथयति गोषदशब्द नाम तत्र उदाहरणविषये सः कथयन् अस्ति। वयम् उदाहरणमपि द्रक्ष्यामः, परन्तु ततः पूर्वं तत्र गोषदादिगणे पठिताः सन्ति ये शब्दाः, तेषां पाठम् एकवारं कुर्मः। तत्र गोषद द्वितीयः शब्दः इषेत्वा, तदनन्तरं मातरिश्वन्, तदनन्तरं देवस्यत्वा, ततः देविरापः, कृष्णोऽस्याखरेष्ठः, देवीं धिया, देविन्धीयं, रक्षोहण, युञ्जान, अञ्जन, प्रभूत, प्रतूर्त, कृशानु, कृशाकु इत्येते शब्दाः गोषदादिगणे पठिताः वर्तन्ते। समीचीनम्। तत्र गोषदकः इति प्रथमतया उदाहरणं प्रदत्तं मूले। गोषदकः तस्य विग्रहम् अथवा अर्थं कथयति व्याख्यातः। गोषदशब्दसंयुक्तः अध्यायः अनुवाकः वा इति। तर्हि गोषद इति इत्यस्मात् शब्दात् वुन् प्रत्ययः, तस्य अकादेशः गोषद अक, यस्य चैत्यनेन दकारोत्तरवर्तिनः अकारस्य लोपः, गोषद् अक गोषदक इति रूपं तत्र सिद्धं भवति। समीचीनम्। अग्रिमम् उदाहरणं वर्तते इषेत्वक इति। तत्र कथयति व्याख्यातः इषेत्वा इति शब्दयुक्त इत्यर्थः। इषेत्वा इति शब्दयुक्तः अध्यायः अनुवाको वा इति। इषेत्वा इत्येवं रीत्या यजुर्वेदस्य खलु आरम्भः भवति। अतः तत्र प्रकृतिवदनुकरणं वर्तते वस्तुतः। इषेत्वा एवं खलु तत्र यथा मूलतः सः दृश्यते तद्वदेव तयोः द्वयोः अनुकरणं विधाय अत्र एकः शब्दः निर्मितः वर्तते, अनुकरणभूतः, अनुकरणरूपः इषेत्वा इति। इषेति तत्र सप्तम्यन्तं वर्तते वस्तुतः।
तर्हि अत्रापि इषेत्वा इत्यस्मात् शब्दात् ऊञ् प्रत्ययः उन् इति प्रत्ययः तत्र विद्यमानस्य उ इत्यस्य अकादेशः एवं खलु। अतः इषेत्वा अक यस्य इत्यनेन आलोपः इषेत् व अक इषेत्वक सुप्रत्ययः सस्य ऋत्वविसर्गे सति इषेत्वकः इति प्रयोगः तत्र सिद्धः भवति। समीचीनम्। ततः अग्रे व्याख्यात्र उच्यते अस्य वामीयम् इत्यत्र उक्तरीत्या सुपोनलुक् पूर्वं भाष्ये उदाहृतम् उदाहरणम् अतो छसूक्तसामनः इत्यत्र भाष्ये उदाहृतमुदाहरणमादाय उक्तवान् खलु व्याख्याता ईषत्। तत्र यथा नाम तत्र सुपः लुक् न भवति कथयति अस्य वामीयम् इत्यत्र उक्तरीत्या सुपः लुक् न भवति। तर्हि पश्यन्तु तस्याः पङ्क्तेः अपि परिष्कारं कुर्मः अधुना। यत्र मम किञ्चित् संशयः जातः आसीत् गतपृष्ठं प्रति गच्छन्तु अधस्तात् द्वितीयां पङ्क्तिं पश्यन्तु किं प्रकृतिपदानुकरणं तत्र आदौ उक्तम् अस्य वामशब्दसंयुक्तम् इत्यर्थः। अग्रे प्रकृतिपदानुकरणम् इत्यस्य अनित्यत्वात् सुपो न लुक् इति तत्र प्रायः नकारः भवेत्। अतः एव अस्य इत्यत्र यः सुप् वर्तते तस्य लुक् न भवति इति भावः। अतः अत्रापि कथयन्नस्ति पश्यन्तु अस्य वामी इत्यत्र उक्तरीत्या सुपो न लुक् अतः तत्र लेखनदोषः अथवा लेखनाभावः कश्चन जातः वर्तते। अतः सा पङ्क्तिः परिष्करणीया। अतः एव मम तत्र संशयः अपि समुपस्थितः आसीत्। समीचीनम्। ततः अस्मिन् सूत्रे एतावानेव विशेषः भवति। अधुना वयम् अग्रिमं सूत्रं पश्यामः। अग्रे सूत्रं भवति तत्र तत्र कुशलः पथः इति। सूत्रे त्रीणि पदानि भवन्ति। तत्र इति अव्ययं भवति सप्तमी द्योतकं कुशलः इति प्रथमान्तं भवति पथः इति च अपि पदं तत्र प्रथमान्तं न पञ्चम्यन्तं भवति। समीचीनम्। पथिन् इति शब्दस्य पञ्चमी विभक्तेः एकवचने पथः इति भवति। गोषदादिभ्यो उन् इत्यस्मात् सूत्रात् तत्र उन् इत्यनुवर्तते। तथिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्येते च अधिकाराः अत्र अनुवर्तन्ते। ततः अत्र सूत्रार्थः अस्ति अस्माभिः द्रष्टव्यः। व्याख्याता सूत्रार्थं कथयन्नस्ति। मूले तु वुन् स्यात् इत्येतावदेव उक्तं। व्याख्याता कथयति सप्तम्यन्तात् इति अर्थः कुतः लब्धः यथा तत्र इति प्रथमं पदं तत्र सप्तमी द्योतकम् अव्ययरूपं वर्तते। अतः सप्तम्यास्त्रल् इत्यनेन त्रल् विधीयते। अतः समीचीनं। कथयति सप्तम्यन्तात् पथिन् शब्दात् पथिन् इत्यस्मात् शब्दात् कुशलः इत्यर्थे वुन् इत्यर्थः। कुशलः इत्यस्मिन् अर्थे वुन् इति प्रत्ययो भवति इति भावः। समीचीनं। तत्र पथकः इति उदाहरणं साध्यते। कः विग्रहः पथिकुशलः पथकः। मार्गे यात्रां कर्तुम् अथवा चलनादिकं कर्तुं यः कुशलः भवति सः पथकः भवति। पथिकः इति प्रयोगः तु भिन्नः, सः पूर्वं साधितः। तत्र पथकः वर्तते। तर्हि पथिन् इत्यस्मात् शब्दात् तत्र वुन् इति प्रत्ययः तस्य अनादेशः भवति पथिन् अन तदनं क्षन्तव्यः अकादेशः भवति पथिन् अका। ततः तत्र न स्तद्धिते इत्यनेन टेर् लोपः भवति। पथ अक पथक सुप्रत्ययः सस्य ऋत्वविसर्गे सति पथकः इति प्रयोगः तत्र सिद्धः भवति।
मूलेऽपि उक्तं पथिकुशलः पथकः इति। व्याख्याता अपि कथयन्नस्ति अकादेशेन स्तद्धिते इति टिरोपः। तावदेव। अग्रे अत्र अस्मिन् सूत्रे तावत् अयमेव विशेषः। अग्रे अत्र सूत्रं वर्तते आकर्षादिभ्यः कन् इति। सूत्रे द्वे पदे स्तः आकर्षादिभ्यः अपरञ्च कन्। आकर्षादिभ्यः इति पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः बहुवचनान्तं भवति। कन् इति प्रथमान्तं भवति। तत्र आकर्षः आदिः येषां ते आकर्षादयः तेभ्यः आकर्षादिभ्यः इत्येवं बहुव्रीहिः अत्र वदन्तव्यः। तत्र कुशलः पथः इत्यस्मात् सूत्रात् कुशलः इत्येनं वर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्येते च अधिकाराः अत्र लभ्यन्ते। समीचीनं। तत्र सूत्रस्य अर्थः कः नाम आकर्षादिगणे पठितेभ्यः शब्देभ्यः तत्र कुशलः इत्यस्मिन् अर्थे कन् प्रत्ययः भवति इति भावः इति सूत्रार्थः। तत्र आकर्षादिगणे ये ये शब्दाः तावत् पठिताः वर्तन्ते तान् अहं सकृत् उच्चारयामि। आकर्ष आकष इत्यपि पाठभेदेन दृश्यते। आकष आकर्ष इति तु अस्ति एव, आकष इत्यपि अस्ति। सरु सन्धिप्रकरणे एकम् उदाहरणं पठितमासीत्, स्मरेयुः भवन्तः। कः सरुः नाम तत्र उपधमानीयत्वं जिह्वामूलीयत्वं न भवति इति प्रत्युदाहरणत्वेन दृष्टमासीत्। सरुः नाम खड्गमुष्टिः इत्यपि तत्र उक्तमासीत्। अग्रे शब्दः वर्तते पिशाच, तदनन्तरं पिचण्ड, अशनि, अश्मन्, निचय, जय, चय, विजय, आचय, नय, पाद, दीप, ह्रद, ह्राद, ह्लाद, गद्गद, शकुनि एतावन्तः शब्दाः अत्र वर्तन्ते। समीचीनं। तत्र सूत्रार्थो ज्ञातः, उदाहरणं पश्यामः। आकर्षे कुशलः आकर्षकः इत्युदाह्रियते। समीचीनम्। आकर्षणक्रियायां यः कुशलः सः आकर्षकः भवति। तर्हि आकर्षशब्दात् कन् तावदेव। कनः क अवशिष्यते, नित् अस्ति, सः आकर्षकः इति प्रयोगः सिद्धः भवति। तत्र व्याख्याता कथयति यद्यपि उना एव अनुवृत्तेः नेदं सिद्ध्यति। किम् उक्तम्? उना एव अनुवृत्ते नेदं सिद्ध्यति, तथापि शकुनिक इत्याद्यर्थं कन्ग्रहणम्। उना एव अनुवृत्तेन इदं सिद्ध्यति इति भावः। उनैवानुवृत्तेन इदं इदं द इत्यस्य उपरि अनुस्वारः लुप्तः अस्ति मम ग्रन्थे, तं स्थापयामि। भवतामपि सः दोषः अस्ति चेत् स्थापयन्तु। किं कथयति? उना अनुवृत्तेन इदं सिद्ध्यति नाम अनुवृत्तः यः वुन् तस्य स्थाने अकादेशं कुर्मः यदि, तदापि सेत्स्यति खलु आकर्षकः इति प्रयोगः। तथापि शकुनिक इत्याद्यर्थं कन्ग्रहणं। तत्र शकुनि इति अन्ते शब्दः पठितः। तत्र यदि वुन् स्यात् तर्हि शकुनिकः इति प्रयोगः लप्स्यते वा? न खलु। ऊ स्थाने अकादेशः, शकुनि अक इलोपः, शकुन्क इति अनिष्टं रूपं लभ्यते स्म। अतः शकुनि इत्याद्यर्थं कन् प्रत्ययः भवतु, तदर्थम् अयम् अस्य कनः आरम्भः कृतः वर्तते इति भावः इति व्याख्यात्रोक्तम्। मूले तत्र इतोपि किञ्चित् अस्ति उच्यमानं। किं कथयति पश्यन्तु। आकषादिभ्यः इति रेफरहितः मुख्यः पाठः, नाम रेफरहितः पाठः वस्तुतः मुख्यतया दृश्यते। आकषादिभ्यः कन् तत्र तथा चेत् तर्हि तु आकषकः इति प्रयोगः स्यात्। आकषः नाम निकषः इति भावः इति तत्र मूले अयमपि कश्चन विचारः उक्तः वर्तते। समीचीनं। नाम आकषकः इत्यादि प्रयोगसाधनाय
अपि कश्चन तत्र पाठभेदः प्रदर्शितः वर्तते इति भावः। सम्यक्। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र तद्धितेषु मत्वर्थीयप्रकरणस्यास्य अस्माकं क्रमे अयं चतुर्थः पाठः सम्पन्नः भवति। नमः सर्वेभ्यः श्रोतृभ्यः।